ನಮಸ್ಕಾರ ಭಕ್ತರೇ. ಇವತ್ತು ಗುರು ಪೂರ್ಣಿಮೆ, ಅಂದರೆ ಇದು ಗುರುಗಳಿಗೆ ಕೃತಜ್ಞತೆ ಸಲ್ಲಿಸಲು ಹಾಗೂ ಗುರುಗಳ ಕೃಪಾಪಾತ್ರರಾಗಲು ಉತ್ತಮ ದಿನ. ಎಲ್ಲರಿಗೂ ಗುರುಪೂರ್ಣಿಮೆಯ ಶುಭಾಶಯಗಳು ಎಂದು ಹೇಳುತ್ತಾ ಈ ಗುರು ಮಂತ್ರವನ್ನು ಕೇಳುವುದರಿಂದ ಸಿಗುವ ಫಲಗಳನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧೆ ಹಾಗೂ ಭಕ್ತಿಯಿಂದ ಗುರುಗಳನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿದರೆ ಗುರು ಸಾಯಿನಾಥರ ಕೃಪೆ ದೊರೆಯುತ್ತದೆ. ಜೀವನದ ಅಂಧಕಾರ ದೂರವಾಗುತ್ತದೆ, ಸುಖ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ದರಿದ್ರರು ಆಗರ್ಭ ಶ್ರೀಮಂತರಾಗುತ್ತಾರೆ. ಮಂತ್ರದಲ್ಲಿ ಇದನ್ನು ಧನಾಢ್ಯಾಂಚ ದಾರಿದ್ರ್ಯಾನ್ಯಃ ಎಂದು ಹೇಳಲಾಗಿದೆ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಯಾರು ದೇವರನ್ನು ಕಾಣುತ್ತಾರೆ ಎಂದು ಹೇಳಿದ್ದಾರೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ: ಸಮಂ ಸರ್ವೇಷು ಭೂತೇಷು ತಿಷ್ಠಂತಂ ಪರಮೇಶ್ವರಂ ವಿನಶ್ಯಸ್ತ್ವಾ ವಿನಶ್ಯಂತಂ ಯಃ ಪಶ್ಯತಿ ಸ ಪಶ್ಯತಿ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ: ಪರಮೇಶ್ವರನು ಸರ್ವಭೂತಗಳಲ್ಲಿ ಸಮನಾಗಿರುವನೆಂದು, ಭೂತಗಳು ನಾಶ ಹೊಂದಿದರೂ ಅವನು ಅವಿನಾಶಿ ಎಂದು ತಿಳಿದವನೇ ನನ್ನನ್ನು ಕಾಣುವನು ಎಂದು. ಭಕ್ತರೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ಶ್ರೀ ಗುರುವೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿ. ಧನಾಢ್ಯಾಂಚ ದಾರಿದ್ರ್ಯಾನ್ಯಃ ಸಮದೃಷ್ಟ್ಯೇವ ಪಶ್ಯತಿ ಕರುಣಾಸಾಗರಂ ದೇವಂ ಸಾಯಿನಾಥಂ ನಮಾಮ್ಯಹಂ. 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 ಧನಾಢ್ಯಾಂಚ ದಾರಿದ್ರ್ಯಾನ್ಯಃ ಸಮದೃಷ್ಟ್ಯೇವ ಪಶ್ಯತಿ ಕರುಣಾಸಾಗರಂ ದೇವಂ ಸಾಯಿನಾಥಂ ನಮಾಮ್ಯಹಂ.
धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति
करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यान् च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्
धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति
करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम् धनाढ्यां च दारिद्र्यान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्